्रह्मणाम् ब्रह्मणस्पतगानः शृण्वन् नो दिभिश्चेदसादनम् श्रीमहागणाधिपतये नमः नमकप्रश्न्यः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतोतयिषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यात तैषु शिवतमा शिवम् बभूव ते धनुः शिवा शरव्या यातवतया नो रुद्रमृडया या ते रुद्रशिवा तनुरघोरापापकाशिनी तया गिरिशन्ताभिचाकशीः यामिषुम् गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरत्रताम् कुरु माहि पुंसेः पुरुषम् जगतु शिवेन वचसात्त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिजगदयक्ष्मगुंसुमना असतो अध्यवोचदधिभक्ता प्रथमो दैव्योऽभिषको अहेगुश्च सर्वान् जम्भजम् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रः सुमङ्गलः ये चे मागम् रुद्राभितो दिक्षुश्रिताः सहस्रशो वैषा बुम्हेण इमहे असौ योऽपसर्पदिनीलग्रीवो विरोहितः उतैनम् गोपा अदृशन्नदृशन्नुदहार्यः उत यैनम् विश्वाभूतानि सदृष्टो मृडयातिनः अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानोऽहन्तेभ्योऽकरम् नमः प्रमुञ्चधन्वनस्त्वमुभयोरार्नियोर्ज्याम् याश्च ते हस्त इषपः परात भगवो वप धे निशीर्यशल्यानाम् मुखाशिवो नः सुमरा भव विज्यम् धनुः कपर्दिनो विशल्यो अनेषन्नश्येषव आभुरस्य निषङ्गतिः या ते हेतिर्मेढुष्टमहस्ते बभूव ते धनुः तया स्वान्विश्वदस्त्वमयक्ष्मया परिभूय नमस्ते अस्त्वायुधा जानतताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यान्तवधम् वने परिदेहन् मनोहेतिरस्मान्वृणक्तु विश्वतः अथो य इषुधिस्तवारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय भगवन्विश्वेश्वराय महादेवायत्रियम्बगायत्रिपुरान्तगायत्रिकाग्निकालाय का कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवेशान्यदिशाञ्चपतये नमो नमो वृक्षेभ्यो हरिवेशेभ्यः पशूनाम् पतये नमो नमः सष्पिञ्जराजत्विषीमदथीनाम् पतये नमो नमो बभ्रुशाय विव्याधिनेऽन्नानाम् पतये नमो नमो हरिकेशायोपवीतिने पुष्टानाम् पतये नमो नमो भवस्य हेच्चैजगताम् पतये नमो नमो रुद्राय तताविने क्षेत्राणाम् पतये नमो नमः सूताय हञ्चाय वनानाम् पतयेन मो नमो रोहिताय स्थपतय वृक्षाणाम् पतयेन नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनाम् पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्नीनाम् पतये नमो नमः कृष्णपीताय धाव सत्त्वनाम् पतये नमः नमः सहमानाय नि्याधिना व्याधिनीनाम् पतये नमो नमः ककुभाय निशङ्गिणे सेनानाम् पतये नमो नमो निषङ्गिणुधिमते तस्कराणाम् पदये नमो नमो वञ्चते परिवञ्चते स्तायूनाम् पदय नमो नमो निचेरवे न वे नमो नमः शृकाविभ्यो जिघागुंसद्भ्यो मूष्णताम् पतय नमो नमो न कञ्चरद्भ्यः प्रकृन्तानाम् पतयेन नमो नम उष्णीषिणे गिरिचराज कुरुञ्चानाम्पदयेन मो नम इषुमद्भ्योऽधन्वाविभ्यश्च वो न मो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो न नम आयच्छद्भ्योऽपिसृजद्भ्यश्च भो न मो नमास्यद्भ्यो विध्यद्भ्यश्च वो नमो मो नम आसीनेभ्यश्च यानेभ्यश्च वो न नमः स्वपद्भ्यो जाग्रद्भ्यश्च मो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च मो नमो नमः स्वभाभ्यः स्वभापदिभ्यश्च मो नमो नमो नमोऽश्वेभ्योऽश्वपदिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च मो नमो नमः पुरणाभ्यस्तृगुंहरेभ्यश्च वो नमो नमो कृत्स्वेभ्यो कृत्स्पदिभ्यश्च वो नमो नमो व्रतेभ्यो व्रातपदिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च मो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च भो न मो नमो रथेभ्यो रथपदिभ्यश्च भो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकार्येभ्यश्च वो नमो नमः कुलालेभ्यः कन्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च मो नमो नम यषुकृद्भ्योऽधन्मकृद्भ्यश्च वो नमो नमो मृगयोभ्यश्वनिभ्यश्च वो नमो नमस्वाभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपदय च नमो नीलग्रीवाय च शिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिभिष्टाय च नमो मेढुष्टमाय च सुमते नमो अह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धये चमो

மந்திரன் வலது கண்கள் சூரியன் இடக்கை சங்கு சக்கரன் பலகை சூரமான் மழு எடுத்த பாத நீழ்முடி எந்த செய்வோம் அப்புறம் உடல் கலந்து நின்ற மாயம் யாவர் காணவல்லே ஓம் நமச்சிவாய நமச்சிவாயம் மல்ல மற்றதல்ல அற்றதல்ல பெரியதல்ல சிறியதல்ல கோசுமாவிதானு

மும் மகண்டமும் ஆணவஞ்செழுத்துளே ஆதியான மூவரும் ஆணவஞ்செழுத்துளே அகாரமும் மகாரமும் ஆணவஞ்செழுத்துளே அடங்களாவலுற்றதே